वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहम् अद्य नवाह्निक महाभाष्ये प्रत्याहाराह्निके अयोगवाह परिचयः इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः अयोगवाहाः इति पारिभाषिकं किञ्चित् पदं व्याकरणशास्त्रे गृह्यते। अयोगवाहानां परिचयः दीयते। तदनन्तरम् अयोगवाहानां कुत्र उपदेशः कार्यः, विशेषरूपेण नाम प्रयोजन विशेषम् उद्दिश्य उपदेशः कार्यो वा, प्रयोजन सामान्यम् अपेक्ष्य उपदेशः कार्यो वा इत्यंशः तत्र प्रस्तूयते। तदनन्तरम् अंशः अयोगवाहानाम् अत्सु अट् प्रत्याहारे उपदेशः कर्तव्यः। किमर्थं? यदि अत्वं सिद्ध्यति तर्हि णत्वम् अड्व्यवायेपि इति नत्वं सिद्ध्यति इति एतादृशं प्रयोजनं विव्रियते। ततः उब्जधातुः प्रयोजनत्वेन दत्तः। अयम् उब्जधातुः उपध्मानीयोपधो वा दकारोपधो वा इति विचारः क्रियते। ततः षत्वं प्रयोजनम् अत्सु शर्षु च उपदेशः कृतः। शर्षु उपदेशस्य जस्त्वम् एकं प्रयोजनम्, एवमेव षत्वम् एकं प्रयोजनम्। जस्त्वं कुत्र? उब्जधातु विषये। अनन्तरम् उब्जधातुः दकारोपधः इत्युक्त्वा तन्निराकृतं। स च अन्यः विषयः पाठ्यांशे विव्रियते। अनन्तरं शर्षुपाठस्य षत्वं प्रयोजनम् इति। एवं रीत्या प्रयोजन विशेषम् अपेक्ष्य अयोगवाहानां पाठः उक्तः। तदनन्तरं किमुक्तम्? अथवा अविशेषेण भवतु, नाम प्रयोजन विशेषं निरपेक्ष्यैव, नाम प्रयोजन सामान्यम् अपेक्ष्य अविशेषेण अयोगवाहानाम् अत्सु शर्षु च पाठः कर्तव्यः इति अपरः अंशः। तस्य प्रयोजनानि संयोगादीनि। संयोगसंज्ञा एवं उपधासंज्ञा, तदनन्तरम् अलोञ्च्यविधिः, द्विर्वचनम् एवं स्थानिवद्भावप्रतिषेधः। एतानि प्रयोजनानि तत्र अयोगवाहानाम् अत्सु शर्षु च उपदेशस्य अत्र पाठ्यांशे विव्रियन्ते। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। अयोगवाहाः पञ्च। अयोगवाहाः नाम प्रक्रियानिर्वाहकाः। अक्षरसमाम्नाये योगः नास्ति, तथापि प्रयोगनिर्वाहकाः। अतएव एते अयोगवाहाः इत्युच्यन्ते। के ते अयोगवाहाः? भाष्ये उक्तम् अनुस्वार विसर्ग जिह्वामूलीय उपध्मानीय नासिक्य यमाः। एते अयोगवाहाः। तत्र अयोगवाहानां पाठः कर्तव्यः। कुतः? अक्षरसमाम्नाये अयोगवाहाः न सन्ति। यदि न सन्ति तर्हि प्रत्याहारैः न गृह्यन्ते। अतः अयोगवाहानाम् अत्सु पाठः कर्तव्यः इत्युक्तम्। तस्य प्रयोजनम् अटाव्यवधानेऽपि अड्व्यवाये इति णत्वसम्पादनम् एकं प्रयोजनम्। ततः किमुक्तम्? शर्षु च पाठः कर्तव्यः इति।
शर्षु पाठस्य प्रयोजनद्वयम् उक्तम्। एकं जस्त्वम्, अपरं षत्वम्। जस्त्वस्य प्रयोजनं कुत्र दत्तम्? उज्ज धातुः उपध्मानीयोपधः इति दृष्ट्या उज्जित इत्यादिकं प्रयोजनत्वेन दत्तम्। इदं जस्त्वस्य योगवाहानां शर्षु पाठस्य जस्त्वं प्रयोजनम्। तदनन्तरं विचारः कृतः अयम् उपध्मानीयोपधो वा दकारोपधो वा इति। तत्सर्वं पाठ्यांशे विव्रियते। अनन्तरं प्रयोजनं षत्वं, षत्वसम्पादनं तत्र प्रयोजनं भवति। कुत्र? शर्षु पाठस्य। सर्पिः सु एवं वर्तते। विसर्गस्य तत्र नुं विसर्जनीय शर्व्यवायेपि यन्त्वेन तत्र किं भवति? शर्षु पाठस्य षत्वम् एकं प्रयोजनं भवति। अटाव्यवधानेपि नुं विसर्जनीय शर्व्यवायेपि, शर् अटा नास्ति, शर् शराव्यवायेपि इन्कुभ्यां परस्य विसर्गस्य षत्वं भवति। तत् प्रयोजनं सम्पादितम्। एवम् एतानि प्रयोजनविशेषम् अपेक्ष्य अट्सु शर्षु च अयोगवाहानां पाठः कृतः। एवं प्रयोजनविशेषम् अपेक्ष्य अट्सु शर्षु पाठं कृत्वा ततः भाष्यकाराः वदन्ति अथवा अविशेषेण उपदेशः कार्यः। अविशेषेण उपदेशः कार्यः। उपदेशः कुत्र? अट्सु शर्षु। तत्र संशयः नास्ति, परन्तु अविशेषेण। पूर्वं किमुक्तं? विशेषेण, नाम प्रयोजनविशेषं णत्वं जस्त्वम् एवं रीत्या प्रयोजनविशेषम् अपेक्ष्य प्रयोजनम् उक्तम्। इदानीम् उच्यते अविशेषेण, नाम प्रयोजनविशेषं न, प्रयोजनसामान्यं। यत्र कुत्रापि प्रयोजनसामान्यमपेक्ष्य अयोगवाहानाम् अट्सु शर्षु च उपदेशः कर्तव्यः। कानि प्रयोजनानि इत्युक्तौ संयोगसंज्ञा, एवमेव उपधासंज्ञा, अलोन्च्य विधिः, द्विर्वचनं, तदनन्तरं स्थानिवद्भाव प्रतिषेधः। एवं पञ्च प्रयोजनानि उक्तानि अयोगवाहानां शर्षु अट्सु च पाठेन संयोगसंज्ञा। यतः उपध्मानीयस्य वा विसर्गस्य वा अल्त्वं सिद्ध्यति, हल्त्वं सिद्ध्यति, हल्त्वं शर्षु पाठेन हल्त्वं सिद्ध्यति। अतः अन्येन हल योगे संयोगसंज्ञा सिद्ध्यति। एवमेव अस्य यदा अल्त्वं सिद्ध्यति अलोन्च्यात् पूर्व उपधा इति पूर्वस्य उपधासंज्ञा सिद्ध्यति। ततः अलोन्च्य विधिः, यतः विसर्गस्य अल्त्वं वर्तते अतः अलोन्च्यस्य इति परिभाषा प्रवृत्या अंच्यस्य यत् कार्यं विसर्गः तत्कार्यं एतस्यापि प्रवर्तते। ततः द्विर्वचनमुक्तं। द्विर्वचनम् उपध्मानीयस्य केन सूत्रेण? अनचि च। उपध्मानीयस्य शर्षु पाठात् यर्त्वं वर्तते अतएव द्वित्वं सिद्ध्यति इति। तदनन्तरं पञ्चमं प्रयोजनमुक्तं स्थानिवत्व प्रतिषेधः। स्थानिवदादेशो नल्विधौ, यदि विसर्गादीनां नाम अयोगवाहानां यदि अल्त्वं स्यात् तदानीमेव अनल्विधौ इति निषेधः प्रवर्तते। एवञ्च पञ्च प्रयोजनानि अविशेषेण अट्सु शर्षु च अयोगवाहानाम् उपदेशस्य कति प्रयोजनानि सन्ति? पञ्च प्रयोजनानि वर्तन्ते। अयोगवाहाः इत्युक्तौ के
अयोगवाहाः अयोगवाह शब्दस्य को वा अर्थः कुत्रापि यदा अचोञ्च्यादिति अथवा हलोनन्तराः संयोगः तद्वत् अयोगवाह इति शब्दस्य अर्थः कुत्रापि नोक्तः केवलं भाष्यकारैः तत्र तादृशशब्दस्य व्युत्पत्तिः तादृशशब्दस्य अर्थः प्रदर्शितः के ते अयोगवाहाः कथम् अयोगवाहाः इति नाम अक्षरसमाम्नाये एतेषां स्थानं नास्ति पूर्वमुक्तम् अनुस्वारादयः अयोगवाहाः इति एतेषाम् अक्षरसमाम्नये माहेश्वरसूत्राणि 14 तत्र वर्णाः उपदिष्टाः अनुस्वारादयः नोपदिष्टाः अपठिताः तथापि वहन्ति नाम प्रयोगं निर्वाहयन्ति अतएव एतेषां कथं नाम अयोगवाहाः अर्थात् को वार्थः अक्षरसमाम्नाये अपठिताः तथापि अक्षरसमाम्नाये एतेषां पाठाभावेपि प्रयोगं निर्वाहयन्ति नाम प्रयोगे दृश्यन्ते प्रक्रिया संपादनद्वारा प्रयोगे दृश्यन्ते अतः एतेषां किमिति नाम अयोगवाहाः किमुक्तं भाष्यकारैः इमे अयोगवाहाः न क्वचित् उपदिश्यन्ते श्रूयन्ते भाष्यकारैः किमुक्तम् इमे अयोगवाहाः न क्वचित् उपदिश्यन्ते श्रूयन्ते तेषां कार्यार्थम् उपदेशः कर्तव्यः इति भाष्यकारैरुक्तम् इमे नाम अयोगवाहाः इदं शब्दः तत्र प्रयुक्तः नाम इमे इत्युक्तत्वेन प्रसिद्धाः कुत्र प्रयोगेषु प्रसिद्धतया दृश्यन्ते परन्तु इमे अयोगवाहाः न क्वचित् उपदिश्यन्ते कुत्रापि नाम वर्णसमाम्नाये वा अन्यत्र वा एतेषाम् उपदेशः नास्ति नास्ति चेत् तर्हि मास्तु इत्युक्तौ श्रूयन्ते इति श्रूयन्ते कुत्र प्रयोगेषु श्रूयन्ते इत्यनेन एतेषां सत्वं ज्ञाप्यते एते वर्तन्ते इति सत्वं ज्ञायते अयोगवाहाः सत्तावन्तः कुतः श्रूयमानत्वात् इति अनुमानाकारः अतः तेषां किमुक्तं तेषां कार्यार्थम् उपदेशः कर्तव्यः इति पश्यन्तु अम् अह अनुस्वार विसर्ग जिह्वामूलीय उपध्मानीय यम यमाः एते अयोगवाहाः इत्युक्तं किल अनुस्वारः विसर्गः तत्र कौमुद्याम् उक्तम् अम् अह इति अचः परौ अनुस्वार विसर्गौ इति एवं जिह्वामूलीयः कुप्वोः कः पौच कखाभ्यां प्राक् अर्धविसर्गसदृशः जिह्वामूलीयः पपाभ्यां प्राक् अर्धविसर्गसदृशः उपध्मानीयः उक्तं किल एवं यमाः वर्गेषु आद्यानां चतुर्णां नाम कख गघ झ झ एतादृशः वर्गेषु आद्यानां चतुर्णां पंचमे परे मध्ये यमः पूर्वसदृशः कश्चन वर्णः आगच्छति तेषां किमिति नाम यम इति अकारान्तः शब्दः यम् इति न प्रत्याहारः यमः इति तस्य नाम एवं अयोगवाहाः एते प्रसिद्धतया प्रयोगेषु श्रूयन्ते अनुस्वारादयः एवं अयोगवाहाः इत्युक्तम् एते तत्तत्सूत्रैः विधीयन्ते कुत्र एकं मोनुस्वारः इति एवं अनुस्वारः विसर्गः खरवसानयोर्विसर्जनीयः
जिह्वामूलीय उपध्मानीय कुत्र कुप्वो कप्पौ च एवं अनुनासिकः परन्तु यमाः कुत्र न कुत्रापि विधीयन्ते इत्युक्तौ वर्गेषु आद्यानां चतुर्णां पंचमे परे मध्ये पूर्वसदृशः वर्णः कश्चन आगच्छति तस्य यम इति नाम एते यमाः कुत्र प्रातिशाख्ये प्रसिद्धाः न लौकिक वाङ्मये उदाहरणं कुत्र पनिक्नी ककार नकारयोः मध्ये नकार परत्वेन मध्ये कः आगतः ककारः आगतः पनिक्नी चख्नतुः अत्र खकारः अग्निः गकारः घ्नन्ति घकारः एते अयोगवाहाः प्रक्रिया निर्वाहाय अक्षरसमाम्नाये अपठिता अपि प्रथमतः उच्यते अयोगवाहानाम् अट्सूपदेशः कर्तव्यः इति अयोगवाहाः अनुस्वारादयः कुत्र उपदेष्टव्याः अट्प्रत्याहारे अट्सु उपदेष्टव्याः इति किमर्थम् अणत्वसम्पादनाय अट्कुप्वाङ्नुं यवायेपि इति अणत्वसम्पादनाय कुत्र उरः केन उरः पेण इति उरः केन यदि अत्र उरः इति किं वर्तते अत्र उपध्मानीयः वर्तते उरः पेण उरः केन इत्यत्र जिह्वामूलीयः वर्तते यदि अयोगवाहानाम् अट्सु पाठः न स्यात् तर्हि अट्त्वं न स्यात् तर्हि अटा व्यवधानाभावेन अट्भिन्नेन व्यवधानात् अणत्वं न स्यात् अतः अणत्वसम्पादनाय अट्त्वम् अपेक्ष्यते यदा अट्सु उपदेशः कृतः तदानीम् एतेषां अनुस्वारादीनाम् अट्त्वं भवति अट्कुप्वाङ्नुं यवायेपि अनेन सूत्रेण अटाव्यवधानात् णत्वं सिद्ध्यति उरः केण उरः पेण इति एते कुत्र अट्सु उपदेष्टव्याः इत्युक्तं कुत्र अकारात् अनन्तरम् इकारात् प्राक् उपदेष्टव्याः इति अकारात् अनन्तरं नाम अट्प्रत्याहारे इकारात् पूर्वं नाम इन् प्रत्याहारे नागच्छन्ति तर्हि किं प्रयोजनम् इत्युक्तौ पयस्सु एकम् उदाहरणं स्वीकुर्मः पयः सु अत्र यदि विसर्गस्य यन्त्वं स्यात् नाम अयोगवाहानाम् इकारानन्तरं यदि पठेयुः तर्हि किं तेषामपि अट्त्वम् इन्त्वम् आगच्छति तर्हि आदेशप्रत्यययोः इन्कुभ्यां परस्य आदेशः प्रत्ययावयवश्च यः सकारः तस्य मूर्धन्यादेशः विधीयते अपदान्तस्य मूर्धन्यादेशः विधीयते इदानीं यदि विसर्गस्य इन्त्वं स्यात् तर्हि षत्वं प्रसज्येत अतः अयोगवाहाः कुत्र पठनीयाः इकारात् पूर्वम् अकार अनन्तरं पठनीयाः एवं संस्कर्ता अत्र यर्त्वेन संस्कर्ता इति अनुस्वारः अनचि च अचः परस्य यरः द्वित्वं विधीयते अचः परस्य नाम अनुस्वारात् परस्य यरः सकारस्य द्वित्वं कुतः
अच् प्रत्याहारे अट्सु पठितः अस्त्वं वर्तते द्वित्वं सिद्ध्यति। अयोगवाहाः शर्षु पठनीयाः। तस्य प्रयोजनद्वयम् उक्तम्। एकं जस्त्वं जष्भावशत्वे इत्युक्तं भाष्ये। जष्भावः शत्वं नाम जस्त्वसम्पादनम् एकं प्रयोजनं, शत्वसम्पादनम् अपरं प्रयोजनं। प्रथमतः प्रथमं प्रयोजनं विचारयामः। अयोगवाहाः कुत्र पठिताः? शर्षु पठिताः। तर्हि जस्त्वं झलाञ्जषुझषि इति कुत्र? उब्जिता उब्जितुम् इति। उब्ज्य धातुः, उब्ज्य धातुः उपध्मानीयोपधः। उब्ज्य धातुः स्वतः उपध्मानीयोपधः। अतः उपध्मानीयस्य नाम अयोगवाहानां शर्षु पाठः कृतः। शर्षु पाठे झल्त्वम् आगच्छति। यदि झल्त्वं तर्हि झल्त्वात् झलाञ्जषुझषि। उपध्मानीयस्य कः सिद्ध्यति? बकारः सिद्ध्यति। कथं? स्थानसाम्यात्। कथं स्थानसाम्यं? कः वर्तते? उपध्मानीयः वर्तते। उपोपध्मानीयानामोष्ठौ तत्तुल्यकः तत्स्थानकः कः वर्तते? बकारः वर्तते। एवं रीत्या उब्जिता उब्जितुम् इति जस्त्वसम्पादनम् अयोगवाहानां शर्षु पाठस्य प्रयोजनं भवितुमर्हति। एतावता किमुक्तम्? उब्जधातुः उपध्मानीयोपधः इत्युक्त्वा अयोगवाहानां शर्षु पाठस्य जस्त्वं प्रयोजनम् इत्युक्तं किल? यदि उपध्मानीयोपधः उब्जधातुः तर्हि दोषः प्रदर्श्यते। कुत्र? उब्जधातोः संप्रत्ययः क्रियते। यदि उपध्मानीयोपधात् उब्जधातोः संप्रत्ययः तदानीम् इडागमे उब्ज इस इदानीम् उपध्मानीयोपधस्य द्वित्वं कार्यम्। उपध्मानीयोपधस्य द्वित्वे अभ्यासकार्ये ततः जस्त्वे उपध्मानीयस्य द्वयोरपि जस्त्वे किं रूपं भवेत्? उबिब्जिषति इति अनिष्टं रूपं स्यात्। उबिब्जिषति इति किं रूपम् इष्टम्? उज्जिजिषति इति रूपम् इष्टम्। तदर्थम् अयम् उब्जधातुः न उपध्मानीयोपधः किन्तु दकारोपधः। इदानीम् उद्ज संप्रत्ययः कृतः। इडागमः द्वित्वं कार्यं। कस्य? नन्द्राः संयोगादयः। नदराः द्विर्न भवन्ति नाम नकार दकार रेफानां द्वित्वं नैव प्रवर्तते। अतः दकारस्य द्वित्वं नास्ति। अजादेर्द्वितीयस्य कस्य द्वित्वं भवति? इदानीं केवलं जि शब्दस्य द्वित्वं भवति। उद् जिजि सति स्तुत्वे उज्जिजिषति इति इष्टं रूपं सिद्ध्यति। अतः अयम् उपध्मानीयोपधः न किन्तु दकारोपधः। अतः शर्षु पाठस्य जस्त्वं प्रयोजनं भवितुं नार्हति इति आक्षेपः कृतः। प्रयोजनं प्रत्याख्यातम्। इदानीं किमुक्तम्? उब्जधातुः दकारोपधः न तु उपध्मानीयोपधः इत्युक्तम्। भवतु यदि दकारोपधः स्यात् तर्हि उब्ज धातोः उद्ज धातोः तृच् प्रत्ययः अथवा तुमुन् प्रत्ययः
इदानीं किं भवति श्चुत्वेन जकारः उज्जिता उज्जितुम् अनिष्टं स्यात् किं भाव्यम् उज्जिता उज्जितुम् इति इष्टं रूपं न स्यात् उज्जिता उज्जितुम् इति अनिष्टं रूपं स्यात् यदि उपध्मानीयोपधः तर्हि जस्त्वेन उपध्मानीयस्य बकारे उज्जिता उज्जितुम् इष्टं रूपं सिद्ध्यति इति आक्षेपः कृतः कस्य उपरि यः दकारोपधः उब्जधातुः इति वदति तस्य उपरि आक्षेपः इदानीं दकारोपधं समर्थयति नाम उब्जधातुः दकारोपधः न तु उपध्मानीयोपधः तर्हि दोषः प्रदर्शितः कुत्र तृच् प्रत्ययान्तस्थले तुमुन्नन्तस्थले किं भवेत् उज्जिता उज्जितुम् इति भवेत् इति दोषः किल इत्युक्तौ अयं दकारोपधः अयम् उज्जधातुः इति यः समर्थयति समर्थकः वर्तते सः वदति असिद्धकाण्डे पूर्वत्रासिद्धम् इति प्रकरणे किं पठ्यते भ उद्जेः इति पठ्यते कुत्र पठ्यते स्तोः श्चुनाश्चुः इति सूत्रस्य अनन्तरं भ उद्जेः इति पठ्यते चुना इति अधिक्रियते अनुवर्तते चुना नाम चवर्गेण योगे दकारस्य भकारः भवति इत्यर्थः एवञ्च इदानीम् उद्ज एवमस्ति किल उद्ज एवं वर्तते तर्हि भ उज्जेः अनेन सूत्रेण दकारस्य भकारः ततः जस्त्वेन भकारस्य बकारे उब्जिता उब्जितुम् इष्टं सिद्ध्यति अतः दकारोपधेऽपि दोषः नास्ति एवञ्च उब्जधातुः दकारोपधः इति इदानीं कश्चन आक्षिपति भ उज्जेः इत्युक्तं किल तर्हि असिद्धप्रकरणे भ उज्जेः इति वक्तव्यम् इत्युक्तौ दकारसमर्थकः वदति न वक्तव्यं नाम भ उज्जेः इति कथनस्य वचनस्य आवश्यकता नास्ति तर्हि कथं सिद्ध्यति तत्र उब्जिता उब्जितुम् इत्यादिकम् इत्युक्तौ भुजनियुज्यौ पाण्युपतापयोः इति सूत्रमस्ति स्मर्यते किल भुजनियुज्यौ भुजः नियुज्यः भुजः पाणिरूपार्थे भुजः उपतापरूपार्थे नियुज्यः घञ् प्रत्ययः घयन्तौ एतौ अत्र चजोः कुघिन्यति इति सूत्रेण कुत्वे प्राप्ते अत्र कुत्वाभावः निपात्यते भुजः एवं नियुज्यः इति प्रकृते निपातनात् किं भवति दकारस्य बकारः भवति कुत्र उद्ज तुमुन् तत्र भुजनियुज्यौ पाण्युपतापयोः निपातनात् तत्र दकारस्य बकारः भवति एवञ्च उब्जितुम् उब्जिता इति रूपद्वयं सिद्ध्यति तदर्थं भ उज्जेः इति वचनस्य आवश्यकता नास्ति इति समाहितं तदानीं कश्चन पुनः आशङ्कां करोति अभ्युद्गः इति अस्ति अभ्युद्गः
अभिपूर्वक उब्जधातुः अभिपूर्वात् उब्जधातोः घञ् प्रत्ययः कृतः घञ् प्रत्यये अभ्युद्गः इति रूपं सम्पादनीयम् इदानीं भवदुक्तरीत्या भुजन्युब्जौ पाण्युपतापयोः इति किल अत्रापि किं भवेत् भुजन्युब्जौ पाण्युपतापयोः इति सूत्रेण तत्र दकारस्य बकारः भवेत् तर्हि अभ्युद्गः इति रूपं कथं सिद्ध्यति इति शङ्का कृता तर्हि तस्य समाधानं वक्तव्यम् किमुक्तं भुजन्युब्जौ पाण्युपतापयोः इति निपातनात् दकारस्य बकारः भवति इत्युक्तम् तर्हि अभ्युद्गः इत्यत्रापि उब्जधातोः घञ् प्रत्यये भवदुक्तरीत्या अत्रापि दकारस्य बकारापत्तिः अभ्युद्गः इति रूपं न सिद्ध्येत् इति किल प्रश्नः तस्य समाधानम् उच्यते भुजन्युब्जौ पाण्युपतापयोः इति नाम पाणिरूपार्थे उपतापरूपार्थे अत्र कः निपात्यते कुत्वा भावः निपात्यते कुत्वा भावः निपात्यते यत्र कुत्वा भावः तत्रैव दकारस्य बकारोऽपि नाम भुजन्युब्जौ पाण्युपतापयोः इति सूत्रम् अकुत्वविषयकं नाम निपातनं दकारस्य बकारनिपातनम् अकुत्वविषयकम् अकुत्वविषयकं नाम यत्र कुत्वस्य प्राप्तिः नाम यत्र कुत्वा भावः निपात्यते तत्रापि तत्रैव दकारस्यापि बकारः भवति इति प्रकृते अभ्युद्गः इत्यत्र अकुत्वविषयकम् उदाहरणं न कुतः चजोः कुघिन्यतोः तत्र कुत्वं प्राप्तम् एवञ्च एतत् कुत्वविषयकं भवति कुतः कुत्वा भावः कस्मिन्नर्थे निपात्यते उपतापे नात्र उपतापः अर्थः कुत्र अभ्युद्गः इत्यत्र एवञ्च कुत्वा भावस्य निपातनं नास्ति यदि कुत्वा भावस्य निपातनं नास्ति तर्हि अकुत्व विषयकत्वाभावेन तत्र कुत्वं तत्र प्रवर्तते अकुत्व विषयकत्वम् अस्ति वा न वा कुत्व विषयकत्वमेव अस्ति अतः तत्र बकार निपातनमपि नास्ति बकार निपातनमपि तत्र नास्ति यत्र कुत्वा भावः तत्रैव दकारस्य बकार निपातनमपि एवञ्च दकारोपधपक्षे अभ्युद्गः इत्यत्र यः दोषः प्रदर्शितः बकारापत्तिः इति स च दोषः वारितः एतावता किमुक्तं बत्वनिपातनं कुत्वा भावविषयकम् अतः दोषः नास्ति अभ्युद्गः इत्यत्र पूर्वं समाहितम् इदानीं समाधानान्तरम् उच्यते नायम् उब्जधातुः अभ्युद्गः इत्यत्र नायम् उब्जधातुः किन्तु अभि उत् पूर्वक उपसर्गद्वयपूर्वक गम धातुः तस्मात् अन्यत्रापि दृश्यते डप्रत्ययः डप्रत्यये डित्वसामर्थ्यात् टिलोपे अभ्युद्गः इति रूपं भवति एवञ्च दकारोपधत्वेपि कुत्रापि दोषः नास्ति अतः उब्जधातुः दकारोपधः अतः षर्षु पाठस्य
జస్త్వం ప్రయోజనం నాస్తి इति इदं प्रयोजनं प्रत्याख्यातम् शर्षु पाठस्य अयोगवाहानां शर्षु पाठस्य अन्यत् प्रयोजनं षत्वं कुत्र सर्पिषु सर्पिः सु एवं वर्तते नुं विसर्जनीय शर्व्यवायेपि इदानीं विसर्गस्य शर्षु पाठत्वे पाठेन शर् अन्तर्गततया शर तेन व्यवधानेपि सकारस्य षत्वं सिद्ध्यति कथं नुं विसर्जनीय शर्व्यवायेपि नुं विसर्जनीय शर्भिः प्रत्येकं व्यवधानेपि इन्कुभ्यां परस्य सस्य षत्वं विधीयते अनेन सूत्रेण विसर्जनीयस्य शर्त्वेन तेन व्यवधानेपि ततः परस्य सकारस्य षत्वं सर्पिषु यदा विसर्जनीयः शरन्तर्गतः तदानीं नुं विसर्जनीय शर्व्यवायेपि इति सूत्रे विसर्जनीयग्रहणस्य आवश्यकता अपि नास्ति इदम् एकं लाघवम् किमुक्तम् अयोगवाहानां शर्षु पाठेन नुं विसर्जनीय शर्व्यवायेपि इति सूत्रे विसर्जनीयग्रहणस्य आवश्यकता नास्ति इत्युक्तम् यथा विसर्जनीयग्रहणस्य आवश्यकता नास्ति तथा नुं ग्रहणस्यापि आवश्यकता नास्ति तस्य अनुस्वारः प्रवर्तते नुं ग्रहणम् अनुस्वारोपलक्षणम् इति विचिन्त्य सः आक्षेपं करोति किमिति नुं ग्रहणमपि मास्तु इति तदानीम् उच्यते सत्यं नुं ग्रहणमपि अनावश्यकमेव तर्हि नुं ग्रहणं व्यर्थं सत् नियमाय कल्पते कोऽयं नियमः यदि अनुस्वारः नुं स्थानिकः स्यात् तत्रैव इदं सूत्रं प्रवर्तते यत्र अन्यस्थानिकः नाम मकारस्थानिकः तत्र अस्य सूत्रस्य प्रवृत्तिः न भवति कुत्र पुंसु तत्र अनुस्वारः वर्तते परन्तु नुं विसर्जनीय शर्व्यवायेपि इति सूत्रस्य प्रवृत्तिः नास्ति कुतः नास्ति तत्र अनुस्वारः मकारस्थानिकः न तु नकारस्थानिकः अतः नियमेन व्यावर्त्यते तत्र सकारस्य षत्वप्राप्तिः नास्ति इदानीम् अविशेषेण नाम प्रयोजनविशेषं निरपेक्ष्य सामान्यतः पूर्वम् अट्सु सर्षु नत्वादिप्रयोजनं मनसि निधाय नाम प्रयोजनम् अपेक्ष्य अट्सु शर्षु च पाठः कर्तव्यः इत्युक्तम् इदानीं किमुच्यते अविशेषेण पाठः कर्तव्यः नाम प्रयोजनविशेषम् अनपेक्ष्य नाम सामान्यतः पाठः कर्तव्यः सामान्यतः कुत्र पाठः कर्तव्यः अट्सु सर्षु च तर्हि कानि सामान्यप्रयोजनानि इत्युक्तौ संयोगसंज्ञा उपधासंज्ञा तदनन्तरम् अलोञ्चविधिः द्विर्वचनं ततः स्थानिवद्भावप्रतिषेधः पञ्चप्रयोजनानि तेषु प्रथमं प्रयोजनं संयोगसंज्ञा इति कुत्र उब्जकः उब्जकः यदि उपध्वानीयः अयोगवाहः कुत्र पठ्यते अट्सु शर्षु च पठ्यते शर्षु पाठात् तस्य हल्त्वं वर्तते तर्हि हल्द्वयसंयोगेन संयोगसंज्ञा वर्तते यदा संयोगसंज्ञा वर्तते संयोगे परे पूर्वस्य गुरुसंज्ञा वर्तते तदानीं गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम्
इति गुरुसंज्ञा उपजकः इति संयोगसंज्ञा अविशेषेण पाठस्य संयोगसंज्ञा एकं प्रथमं प्रयोजनम् द्वितीयं प्रयोजनं भवति उपधा संज्ञा उपधा नाम अलोन्च्यात् पूर्व उपधा अन्त्यादलः पूर्वः वर्णः उपधा संज्ञः स्यात् कुत्र निष्कृतं दुष्कृतं निहीकृतम् इति पश्यामः अत्र इदुदुपधः उपधात्वं कदा संगच्छते अन्त्यादलः पूर्वो वर्णः इदानीम् अयोगवाहाः अट्सु शर्षु च पठिताः अतः विसर्गस्य अल्त्वमस्ति विसर्गस्य अल्त्वेन अलः पूर्वस्य पूर्वः यः नि इत्यत्र इकारः वर्तते सः उपधात्मकः भवति तर्हि इदुपधत्वेन इदुदुपधस्य च प्रत्ययस्य इति तत्र किं भवति तत्र षत्वं सिद्ध्यति विसर्गस्य षत्वं सिद्ध्यति निष्कृतं दुष्कृतम् इति एवमेव अलोन्च्य विधिः उपधा संज्ञा एवमेव अलोन्च्य विधिः अलोन्च्यस्य अन्त्यस्य तत्र किं वर्तते विसर्जनीयस्य सः इति किल विसर्जनीयस्य सः किं वक्तव्यं विसर्जनीयान्तं यत् पदं तस्य किं भवति सत्वं भवति इदानीं विसर्जनीयान्तं यत् पदं तस्य अलोन्च्यस्य इति परिभाषया अन्त्यस्य विसर्गस्य सत्वं भवति वृक्षस्तरति सत्वं भवति कदा यदि तस्य अल्त्वं वर्तते तदानीमेव अलोन्च्यस्य इति परिभाषया अन्त्यस्य विसर्गस्य सत्वं भवति प्रयोजनं निराक्रियते किमिति इदुदुपधस्य च प्रत्ययस्य इति किल प्रयोजनमुक्तं तत्र इदुदुपधस्य इति विसर्जनीयस्य यदि विशेषणं तदानीं भवदुक्तरीत्या तत्र इदुदुपधत्व सम्पादनाय अल्त्वम् अपेक्ष्यते परन्तु इदुदुपधस्य इति सकारस्य विशेषणं कथम् इदुदुपधस्य सकारस्य यः विसर्गः तस्य षत्वं भवति इति एवं रीत्या कथने इदुदुपधत्व सम्पादनाय अयोगवाहानाम् अट्सु कथन आवश्यकता नास्ति अर्थात् उपधा संज्ञा प्रयोजनं भवितुं नार्हति उपधा संज्ञां विनैव प्रकारान्तरेण तत्र षत्वं सम्पादितं समाधानान्तरमुच्यते अथवा उपधा ग्रहणमेव मास्तु पूर्वं किमुक्तम् इदुदुपधस्य इति सकारस्य विशेषणम् इत्युक्तम् इदानीम् उपधा ग्रहणमेव मास्तु इदुदुपधस्य इदुभ्याम् उत्तरस्य षत्वं भवति इदुभ्याम् उत्तरस्य प्रत्ययभिन्नस्य विसर्गस्य षत्वं भवति इति एवञ्च इदुभ्याम् उत्तरस्य उपधाग्रहणं नास्ति अतः अत्र अयोगवाहानाम् अट्सु उपदेशस्य उपधा संज्ञा प्रयोजनम् इति प्रयोजनं निराकृतम् षर्षु अयोगवाहानां पाठस्य अलोन्च्यविधिः प्रयोजनम् इत्युक्तं कुत्र पूर्वम् उक्तं तदेव मया उच्यते विसर्जनीयस्य सः इति वर्तते विसर्जनीयान्तं यत् पदं तस्य विसर्गः अलोन्च्यस्य षष्ठी निर्दिष्टस्य अंशस्य अलः आदेशः भवति किल अलोन्च्यस्य इति परिभाषा प्रवर्तते
अंत्यस्य अलः यदि वृक्षः तरति यदि विसर्गस्य अल्त्वं न स्यात् तर्हि तस्य सत्वं न भवेत् एवं अलोञ्चस्य इति परिभाषया अंत्यस्य विसर्गस्य सत्वसम्पादनाय विसर्गस्य किम् अपेक्ष्यते अल्त्वम् अपेक्ष्यते तदर्थम् अयोगवाहानाम् अट्सु सर्षु च पाठः कर्तव्यः इति इदमपि प्रयोजनं निराक्रियते पूर्वं प्रयोजनं किं निराकृतं तत्र संयोगसंज्ञा अनन्तरम् उपधासंज्ञा इदानीम् अलोञ्च्यविधिः एतदपि निराक्रियते कथं निराक्रियते निर्दिश्यमानस्य आदेशाः भवन्ति इति योऽयं निर्दिष्टः तस्यैव आदेशः भवति विसर्जनीयस्य सः कः निर्दिष्टः विसर्गः निर्दिष्टः अतः विसर्गस्यैव सत्वं भवति तदर्थम् एतत् अलोञ्च्यविधिः प्रयोजनं भवितुं नार्हति अविशेषेण उपदेशस्य अन्यत् प्रयोजनमुक्तं द्विर्वचनं नाम उपध्मानीयस्य द्विर्वचनं प्रयोजनमिति उरः कः उरः पः अत्र उपध्मानीयः जिह्वामूलीयः अनचि च इति सूत्रेण यरः द्वित्वं कर्तव्यम् यदि अट्सु शर्षु च यदि पाठः वर्तते तदानीम् अचः परस्य यरः द्वित्वं सिद्ध्यति एवं द्विर्वचनसम्पादनम् एकम् अस्य प्रयोजनं भवितुमर्हति परन्तु उपध्मानीयस्य जिह्वामूलीयस्य वा यदि द्वित्वं क्रियते तर्हि द्वित्वं भवति पर्जन्यवल्लक्षणप्रवृत्तिः परन्तु उच्चारणे सौकर्यमस्ति वा सौकर्यं नास्ति अस्तीति धिया तत् प्रयोजनमुक्तम् अविशेषेण उपदेशस्य पञ्चमं प्रयोजनं भवति स्थानिवद्भावप्रतिषेधः इति सोपदादौ इति किल सूत्रं को वार्थः विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः व्यूढोरस्केन व्यूढम् उरः यस्य सः व्यूढोरस्कः अत्र विसर्गस्य सकारः कृतः व्यूढोरस्कः उरः केन तत्र विसर्गस्य अट्वमस्ति उरः केन विसर्गस्य अट्वेन यथा अट्कुप्वाङ्नुं यवायेपि इति सूत्रेण णत्वं प्राप्नोति तथा प्रकृते व्यूढोरस्केन कस्य सकारः कृतः विसर्गस्य सकारः कृतः सत्वस्य स्थानिवद्भावेन विसर्गत्वात् अट्वं वर्तते यदि अट्वं वर्तते तर्हि अटाव्यवधाने अट्कुप्वाङ्नुं यवायेपि इति सूत्रेण उरक्केन इतिवत् व्यूढोरस्केन इत्यत्रापि णत्वं प्राप्नोति अतः स्थानिवद्भाव प्रतिषेधः वक्तव्यः अत्र अयोगवाहानाम् अट्सु शर्षु च पठितः अतः अल्त्वं वर्तते विसर्गः अल् भवति अलाश्रयम् अलम् आश्रित्य कार्यं प्रवर्तते अतः अल्विधिः भवति यदि अल्विधिः भवति स्थानिवदादेशो अनल्विधौ इति निषेधः प्रवर्तते अतः स्थानिवत्वम् अत्र नास्ति यदि स्थानिवद्भावः नास्ति तर्हि सकारस्य स्थानिवद्भावाभावेन विसर्गत्वं नास्ति अट व्यवधानेन तत्र णत्वं प्रवर्तते इति आपत्तिरपि अत्र नास्ति एवं पञ्चप्रयोजनानि दर्शितानि परन्तु संयोग संज्ञा उब्जधातुः प्रदर्शितः परन्तु दकारोपधः इत्युक्तं तत्प्रयोजनं भवितुं नार्हति द्वितीयं प्रयोजनं तिरस्कृतम् इदुपधस्य उपधाग्रहणं मास्तु इति तृतीयं प्रयोजनम् अलोञ्च्यविधिः तदपि निराकृतं कथं निर्दिश्यमानस्य आदेशाः भवन्ति इति प्रयोजनत्रयं निराकृतं
కేవలం చతుర్థం పంచమం ప్రయోజనం ఏతద్వయమేవ అవశిష్టం. తత్రాపి చతుర్థ ప్రయోజన విషయే ఉచ్చారణే క్లేశः వర్తతే. తథాపి చతుర్థం నామ ద్విర్వచనం తథా స్థానివత్వ ప్రతిషేధः. ఏతద్వయం అవిశేషేణ ఉపదేశస్య అయోగవాహానాం అవిశేషేణ ఉపదేశస్య ప్రయోజనం ఇది.